सर्वसाधनहीनस्य पराधीनस्य सर्वथा पापपीनस्य दीनस्य श्रीकृष्णशरणं मम। संसारसुखसम्प्राप्ति सन्मुखस्य विशेषता वही मूर्खस्य सततं श्रीकृष्णशरणं मम। सदा विषयकामस्य देहारमस्य सर्वथा दुष्टस्वभाववामस्य श्रीकृष्णशरणं मम। संसार सर्वदुष्ट धर्मभ्रष्ट दुर्मते लौकिकप्राप्तिकामस्य श्रीकृष्णशरणं मम। विस्मृतिस्वैधर्मस्य कर्ममोहितचेतस स्वरूपज्ञानशून्यस्य श्रीकृष्णशरणं मम। संसारसिन्धुमग्नस्य भग्नभावस्य दुष्कृते दुर्भावलग्नमनस श्रीकृष्णशरणं मम। विवेकधैर्यभक्त्यादि रहितस्य निरन्तरं विरुद्धकारणासक्ते श्रीकृष्णशरणं मम। विषयाक्रान्तदेहस्य वैमुखहृत्सन्मते इन्द्रियास्रगृहीतस्य श्रीकृष्णशरणं मम। एतदष्टकपाठेन एतदुक्तार्थभावनात् निज आचार्यपदाम्भोज सेवको दैन्यमाप्नुयात्। इति हरिदासवैरविरचितं श्रीकृष्णशरणाष्टकं सम्पूर्णम्। सर्वसाधनहीनस्य पराधीनस्य सर्वथा पापपीनस्य दीनस्य श्रीकृष्णशरणं मम। संसारसुखसम्प्राप्ति सन्मुखस्य विशेषता वही मूर्खस्य सततं श्रीकृष्णशरणं मम। सदा विषयकामस्य देहारमस्य सर्वथा दुष्टस्वभाववामस्य श्रीकृष्णशरणं मम। संसार सर्वदुष्ट धर्मभ्रष्ट दुर्मते लौकिकप्राप्तिकामस्य श्रीकृष्णशरणं मम। विस्मृतिस्वैधर्मस्य कर्ममोहितचेतस स्वरूपज्ञानशून्यस्य श्रीकृष्णशरणं मम। संसारसिन्धुमग्नस्य भग्नभावस्य दुष्कृते दुर्भावलग्नमनस श्रीकृष्णशरणं मम। विवेकधैर्यभक्त्यादि रहितस्य निरन्तरं विरुद्धकारणासक्ते श्रीकृष्णशरणं मम। विषयाक्रान्तदेहस्य वैमुखहृत्सन्मते इन्द्रियास्रगृहीतस्य श्रीकृष्णशरणं मम। एतदष्टकपाठेन एतदुक्तार्थभावनात् निज आचार्यपदाम्भोज सेवको दैन्यमाप्नुयात्। इति हरिदासवैरविरचितं श्रीकृष्णशरणाष्टकं सम्पूर्णम्। सर्वसाधनहीनस्य पराधीनस्य सर्वथा पापपीनस्य दीनस्य श्रीकृष्णशरणं मम। संसारसुखसम्प्राप्ति सन्मुखस्य विशेषता वही मूर्खस्य सततं श्रीकृष्णशरणं मम। सदा विषयकामस्य देहारमस्य। वामस्य सर्वथा दुष्ट स्वभाव वामस्य श्रीकृष्ण शरणं मम। संसार सर्वदुष्ट धर्मभ्रष्ट दुर्मते लौकिक प्राप्तिकामस्य श्रीकृष्ण शरणं मम। विस्मृति स्वधर्मस्य कर्ममोहित चेतस स्वरूपज्ञानशून्यस्य श्रीकृष्ण शरणं मम। संसारसिन्धुमग्नस्य भग्नभावस्य दुष्कृते दुर्भावलग्नमनस श्रीकृष्ण शरणं मम। विवेकधैर्यभक्त्यादि रहितस्य निरन्तरं विरुद्धकारणासक्ते श्रीकृष्ण शरणं मम। विषयाक्रान्तदेहस्य वैमुखहितसन्मते इन्द्रियास्रगृहीतस्य श्रीकृष्ण शरणं मम। एतदष्टकपाठेन हेतदुक्तार्थभावनात् निज आचार्यपदाम्भोज सेवको दैन्यमाप्नुयात्। इति हरिदास वैरविरचितं श्रीकृष्ण शरणाष्टकं सम्पूर्णम्। सर्वसाधनहीनस्य पराधीनस्य सर्वथा पापपीनस्य दीनस्य श्रीकृष्ण शरणं मम। संसारसुखसम्प्राप्ति सन्मुखस्य विशेषता वही मूर्खस्य सततं श्रीकृष्ण शरणं मम। सदा विषयकामस्य देहारमस्य सर्वथा दुष्टस्वभाव वामस्य श्रीकृष्ण शरणं मम। संसार सर्वदुष्ट धर्मभ्रष्ट दुर्मते लौकिक प्राप्तिकामस्य श्रीकृष्ण शरणं मम। विस्मृति स्वधर्मस्य कर्ममोहित चेतस स्वरूपज्ञानशून्यस्य श्रीकृष्ण शरणं मम। संसारसिन्धुमग्नस्य भग्नभावस्य दुष्कृते दुर्भावलग्नमनस श्रीकृष्ण शरणं मम। विवेकधैर्यभक्त्यादि रहितस्य निरन्तरं विरुद्धकारणासक्ते श्रीकृष्ण शरणं मम। विषयाक्रान्तदेहस्य वैमुखहितसन्मते इन्द्रियास्रगृहीतस्य श्रीकृष्ण शरणं मम। एतदष्टकपाठेन हेतदुक्तार्थभावनात् निज आचार्यपदाम्भोज सेवको दैन्यमाप्नुयात्। इति हरिदास वैरविरचितं श्रीकृष्ण शरणाष्टकं सम्पूर्णम्। सर्वसाधनहीनस्य पराधीनस्य सर्वथा पापपीनस्य दीनस्य श्रीकृष्ण शरणं मम। संसारसुखसम्प्राप्ति सन्मुखस्य विशेषता वही मूर्खस्य सततं श्रीकृष्ण शरणं मम। सदा विषयकामस्य देहारमस्य सर्वथा दुष्टस्वभाव वामस्य श्रीकृष्ण शरणं मम। संसार सर्वदुष्ट धर्मभ्रष्ट दुर्मते लौकिक प्राप्तिकामस्य श्रीकृष्ण शरणं मम। विस्मृति स्वधर्मस्य कर्ममोहित चेतस स्वरूपज्ञानशून्यस्य श्रीकृष्ण शरणं। संसारसिन्धुमग्नस्य भग्नभावस्य दुष्कृते दुर्भावलग्नमनस श्रीकृष्णशरणं मम। विवेकधैर्यभक्त्यादि रहितस्य निरन्तरं विरुद्धकारणासक्ते श्रीकृष्णशरणं मम। विषयाक्रान्तदेहस्य वैमुखहृत्सन्मते इन्द्रियास्रगृहीतस्य श्रीकृष्णशरणं मम। एतदष्टकपाठेन हेतदुक्तार्थभावनात् निज आचार्यपदाम्भोज सेवको दैन्यमाप्नुयात्। इति हरिदासवैर्यविरचितं श्रीकृष्णशरणाष्टकं सम्पूर्णम्। सर्वसाधनहीनस्य पराधीनस्य सर्वथा पापपीनस्य दीनस्य श्रीकृष्णशरणं मम। संसारसुखसम्प्राप्ति सन्मुखस्य विशेषता वही मूर्खस्य सततं श्रीकृष्णशरणं मम। सदा विषयकामस्य देहारमस्य सर्वथा दुष्टस्वभाववामस्य श्रीकृष्णशरणं मम। संसारसर्वदुष्ट धर्मभ्रष्ट दुर्मते लौकिकप्राप्तिकामस्य श्रीकृष्णशरणं मम। विस्मृतिस्वैधर्मस्य कर्ममोहितचेतस स्वरूपज्ञानशून्यस्य श्रीकृष्णशरणं मम। संसारसिन्धुमग्नस्य भग्नभावस्य दुष्कृते दुर्भावलग्नमनस श्रीकृष्णशरणं मम। विवेकधैर्यभक्त्यादि रहितस्य निरन्तरं विरुद्धकारणासक्ते श्रीकृष्णशरणं मम। विषयाक्रान्तदेहस्य वैमुखहृत्सन्मते इन्द्रियास्रगृहीतस्य श्रीकृष्णशरणं मम। एतदष्टकपाठेन हेतदुक्तार्थभावनात् निज आचार्यपदाम्भोज सेवको दैन्यमाप्नुयात्। इति हरिदासवैर्यविरचितं श्रीकृष्णशरणाष्टकं सम्पूर्णम्। सर्वसाधनहीनस्य पराधीनस्य सर्वथा पापपीनस्य दीनस्य श्रीकृष्णशरणं मम। संसारसुखसम्प्राप्ति सन्मुखस्य विशेषता वही मूर्खस्य सततं श्रीकृष्णशरणं मम। सदा विषयकामस्य देहारमस्य सर्वथा दुष्टस्वभाववामस्य श्रीकृष्णशरणं मम। संसारसर्वदुष्ट धर्मभ्रष्ट दुर्मते लौकिकप्राप्तिकामस्य श्रीकृष्णशरणं मम। विस्मृतिस्वैधर्मस्य कर्ममोहितचेतस स्वरूपज्ञानशून्यस्य श्रीकृष्णशरणं मम। संसारसिन्धुमग्नस्य भग्नभावस्य दुष्कृते दुर्भावलग्नमनस श्रीकृष्णशरणं मम। विवेकधैर्यभक्त्यादि रहितस्य निरन्तरं विरुद्धकारणासक्ते श्रीकृष्णशरणं मम। विषयाक्रान्तदेहस्य वैमुखहृत्सन्मते इन्द्रियास्रगहितस्य श्रीकृष्ण शरणं मम। एतदस्तकपाठेन एतदुक्तार्थभावनात् निज आचार्य पदाम्बोज सेवको दैन्यमाप्नुयात्। इति हरिदास वैर्विरचितं श्रीकृष्ण शरणाष्टकं सम्पूर्णम्। सर्वसाधनहीनस्य पराधीनस्य सर्वथा पापपीनस्य दीनस्य श्रीकृष्ण शरणं मम। संसार सुख संप्राप्ति सन्मुखस्य विशेषता वही मूर्खस्य सततं श्रीकृष्ण शरणं मम। सदा विषय कामस्य देहारमस्य सर्वथा दुष्टस्वभाववामस्य श्रीकृष्ण शरणं मम। संसार सर्वदुष्ट धर्मभ्रष्ट दुर्मते लौकिक प्राप्तिकामस्य श्रीकृष्ण शरणं मम। विस्मृति स्वधर्मस्य कर्ममोहित चेतस स्वरूपज्ञानशून्यस्य श्रीकृष्ण शरणं मम। संसारसिन्धुमग्नस्य भग्नभावस्य दुष्कृते दुर्भावलग्नमनस श्रीकृष्ण शरणं मम। विवेकधैर्यभक्त्यादि रहितस्य निरन्तरं विरुद्धकारणासक्ते श्रीकृष्ण शरणं मम। विषयाक्रान्तदेहस्य वैमुखहृत्सन्मते इन्द्रियास्रगहितस्य श्रीकृष्ण शरणं मम। एतदस्तकपाठेन एतदुक्तार्थभावनात् निज आचार्य पदाम्बोज सेवको दैन्यमाप्नुयात्। इति हरिदास वैर्विरचितं श्रीकृष्ण शरणाष्टकं सम्पूर्णम्। सर्वसाधनहीनस्य पराधीनस्य सर्वथा पापपीनस्य दीनस्य श्रीकृष्ण शरणं मम। संसार सुख संप्राप्ति सन्मुखस्य विशेषता वही मूर्खस्य सततं श्रीकृष्ण शरणं मम। सदा विषय कामस्य देहारमस्य सर्वथा दुष्टस्वभाववामस्य श्रीकृष्ण शरणं मम। संसार सर्वदुष्ट धर्मभ्रष्ट दुर्मते लौकिक प्राप्तिकामस्य श्रीकृष्ण शरणं मम। विस्मृति स्वधर्मस्य कर्ममोहित चेतस स्वरूपज्ञानशून्यस्य श्रीकृष्ण शरणं मम। संसारसिन्धुमग्नस्य भग्नभावस्य दुष्कृते दुर्भावलग्नमनस श्रीकृष्ण शरणं मम। विवेकधैर्यभक्त्यादि रहितस्य निरन्तरं विरुद्धकारणासक्ते श्रीकृष्ण शरणं मम। विषयाक्रान्तदेहस्य वैमुखहृत्सन्मते इन्द्रियास्रगहितस्य श्रीकृष्ण शरणं मम। एतदस्तकपाठेन एतदुक्तार्थभावनात् निज आचार्य पदाम्बोज सेवको दैन्यमाप्नुयात्। इति हरिदास वैर्विरचितं श्रीकृष्ण शरणाष्टकं सम्पूर्णम्। सर्वसाधनहीनस्य। दीनस्य पराधीनस्य सर्वथा पापपीनस्य दीनस्य श्रीकृष्ण शरणं मम। संसार सुख संप्राप्ति सन्मुखस्य विशेषता वही मूर्खस्य सततं श्रीकृष्ण शरणं मम। सदा विषय कामस्य देहारमस्य सर्वथा दुष्टस्वभाववामस्य श्रीकृष्ण शरणं मम। संसार सर्वदुष्ट धर्मभ्रष्ट दुर्मते लौकिक प्राप्तिकामस्य श्रीकृष्ण शरणं मम। विस्मृति स्वधर्मस्य कर्ममोहितचेतस स्वरूपज्ञानशून्यस्य श्रीकृष्ण शरणं मम। संसारसिन्धुमग्नस्य भग्नभावस्य दुष्कृते दुर्भावलग्नमनस श्रीकृष्ण शरणं मम। विवेकधैर्यभक्त्यादि रहितस्य निरन्तरं विरुद्धकारणासक्ते श्रीकृष्ण शरणं मम। विषयाक्रान्तदेहस्य वैमुखहृत्सन्मते इन्द्रियास्रगृहीतस्य श्रीकृष्ण शरणं मम। एतदष्टकपाठेन एतदुक्तार्थभावनात् निज आचार्य पदाम्भोज सेवको दैन्यमाप्नुयात्। इति हरिदास वैर्यविरचितं श्रीकृष्ण शरणाष्टकं सम्पूर्णम्। सर्वसाधनहीनस्य पराधीनस्य सर्वथा पापपीनस्य दीनस्य श्रीकृष्ण शरणं मम। संसार सुख संप्राप्ति सन्मुखस्य विशेषता वही मूर्खस्य सततं श्रीकृष्ण शरणं मम। सदा विषय कामस्य देहारमस्य सर्वथा दुष्टस्वभाववामस्य श्रीकृष्ण शरणं मम। संसार सर्वदुष्ट धर्मभ्रष्ट दुर्मते लौकिक प्राप्तिकामस्य श्रीकृष्ण शरणं मम। विस्मृति स्वधर्मस्य कर्ममोहितचेतस स्वरूपज्ञानशून्यस्य श्रीकृष्ण शरणं मम। संसारसिन्धुमग्नस्य भग्नभावस्य दुष्कृते दुर्भावलग्नमनस श्रीकृष्ण शरणं मम। विवेकधैर्यभक्त्यादि रहितस्य निरन्तरं विरुद्धकारणासक्ते श्रीकृष्ण शरणं मम। विषयाक्रान्तदेहस्य वैमुखहृत्सन्मते इन्द्रियास्रगृहीतस्य श्रीकृष्ण शरणं मम। एतदष्टकपाठेन एतदुक्तार्थभावनात् निज आचार्य पदाम्भोज सेवको दैन्यमाप्नुयात्। इति हरिदास वैर्यविरचितं श्रीकृष्ण शरणाष्टकं सम्पूर्णम्।